ఓం శ్రీ మహాగణాధిపతయ నమ ఓం శ్రీ మహా సరస్వత్యే నమ వెల్కమ్ టు లాన్యాస్ లైన్స్ ఫ్రెండ్స్ ఫ్రెండ్స్ ఈరోజు శ్రీ వెంకటేశ్వర స్తోత్రం చక్కగా పాడి మీకు వినిపించబోతున్నాను కమల కుచచు కంకుమతో నీలతనో कमलायतलोचनलोकपते विजयी भववेङ्कटशैलपते स चतुर्मुखषिण्मुखपञ्चमुखप्रमुखाखिलदैवतमौलिमणे शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसते भरितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे धिवेङ्कटशैलमुदारमतेर्जनताभिमतादिकदानरतात् परदेवतया गदिता परं कलये कलवेणुरवावस गोपवधू स्मरकोटिसमात् प्रतिवल्लविकाभिमतात् सुकदात् वसुदे वसुतान्न परं कलये अभिरामगुणाकरदा शरदे जगदे विभो वरदो भवदेव दया जलदे अवनीतनया कमनीयकरं रजनीकरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोघसरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे विना वेङ्कटेशं ननादो ननाद सदा वेङ्कटेशं स्मरामि स्मरामि हरे हरेवेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ विना वेङ्कटेशं ननादो ननाद सधा वेङ्कटेशं स्मरामि स्मरामि हरेवेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ अहं धूरतस्ते पदाम्भोजयुग्मा प्रणामेच्छयागत्य सेवां करोमि सकृत्सेवयानि च सेवा, सेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश अज्ञानिना मया दोष न शेषान् विहितान् हरे क्षमस्व त्वं क्षमस्व त्वं शेषशैलसिखामणि अज्ञानिना मया दोष न शेषान् विहितान् हरे क्षमस्व त्वं क्षमस्व त्वं शेषशैलसिखामणि सर्वं श्रीकृष्णार्पणमस्तु श्रीवेङ्कटेश्वरस्तोत्रं सम्पूर्णम्